मङ्गलं दिशतु मे विनायकः मङ्गलं दिशतु मे सरस्वती मङ्गलं दिशतु मे माहेश्वरी मङ्गलं दिशतु मे सदाशिवः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः भूमोस्खलितपादानां भूमिरेवापलम्बनं त्वयि जाता अपराधानां त्वमेव शरणं शिवे काषायवस्त्रकरं कमण्डलदण्डकरं दोषादिकरमकरं तुरीयानन्दपरं भूषान् विभूतिरुद्राक्ष स्फटिकमालाधरं वेषान् श्रीकैलासनाथ శంకర సద్గురుం భజే. ఇవి 4 ధ్యాన శ్లోకాలు. ముందు ఇవి పాడాలి. ఇప్పుడు సౌందర్యలహరి శ్లోకం 1, 2 నాటరాగ ఛాయలో వస్తాయి. శివశక్తాయుక్తో యది భవతి శక్తః ప్రభవితుం न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयांसुं पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकान् विकलं वहत्येनौ शौरिः कथमपि सहस्रेण शिरसां हरः संशुद्धयिनो भजति भसितो दोलनवे